श्री आंजनेय नवरत्नमाला स्तोत्रम् ततो रावण नीतायाः सीतायाः शत्रुकर्षनः येष पदमन्वेष्टुम् चारणाचरिते पथि यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव स्मृतिर्मतिर्धृतिर्दाक्ष्यम् सकर्मसु न सीदति अनिर्वेदश्रियो मूलम् अनिर्वेदः परम् सुखम् अनिर्वेदो हि सततम् सर्वार्थेषु प्रवर्तकः नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः प्रियान्नः सम्भवेद्दुःखम् अप्रियादधिकम् भयम् ताभ्याम् हि ये वियुज्यन्ते नमस्तेषाम् महात्मनाम् रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे जयत्यति बलो रामो लक्ष्मणश्च महाबलः दासोऽहम् कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः यद्यस्ति पतिशुश्रूषा यद्यस्ति चरितम् तपः यदि वास्त्येकपत्नी त्वम् शीतो भव हनूमतः निवृत्तवनवासन्तम् त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायाम् क्षिप्रम् द्रक्ष्यसि राघवम्।